राजाधिराजाय प्रसज्ञसाहिने नमो वयं वैश्रवणाय कुर्महे समे कामाङ्कामकामाय मह्यं कामेश्वरो वैश्रवणो दधातु कुबेराय वैश्रवणाय महाराजाय नमः। ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः। अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारस्त्वमिन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मस्त्वं प्रजापतिः त्वं ददाप आपो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवः सुवरम्। न कर्मणा न प्रजया धनेन त्यागेनैक अमृतत्वमानशः परेण नाहं निहितं गुहायां बिभ्राजचेदत्यतयो विशन्ति। वेदान्त विज्ञान सुनिश्चितार्था संन्यास योगा यदय शुद्ध सत्त्वाः ते ब्रह्मलोके तु परान्तकाले परामृता परिमुच्छन्ति सर्वे। दह्रं पापं परमेष्वभूतं यत्पुण्डरीकं पुरमध्यदग्धस्थम् तत्रापि दग्रं गगनं विशोक तस्मिन् यदन्तस्तदुपासितव्यम्। यो वेदाधोस्वरप्रोज्ञो वेदान्ते च प्रतिष्ठितः तस्य प्रकृति।